निराकारं कारमूलं पूर्णं निराकारं
सूतवाचम् पूजां तु कृतवान् साधु मङ्गलाचारपूर्विकां ब्रह्मणेभ्यो धनं दत्त्वा एकस्मिन् काले तु काष्ठेतास्माकं बहिकाष्ठसंस्थाप्य विपश्यन्तो सूर्यापीडात्माता विक्रम पुष्पाभाजं पाणिपत्यादिकाः बटा माटी पली है ना आगे पीछे कर चिंता बृहत् तदा तदुकांतो वचनं तेदमृतं किमर्थं प्रतिरात्मना संशया अधश्चरणं याम वांछिता तोषधि जामात्रवत्तं सुत्वात् दासवस्तात् दिष्ट्वात् तद्दण्डं भक्त्वा नत्वा गुरुवाय सादरं समस्व च प्राथमीयं तवं सन्निधौ एवं पुनः नत्वा महासूका बृहत् गुरुवात् कण्ठन्ति विरन्तं लोकिदा महारुद्रश्रवेवाक्यं मम पुरारूपं तस्मात् भगवद्वाक्यम् अस्ति तत् सुमुखतः राजुर्वाच
नमः